ഹാത്മ്യം നാലാമധ്യം മഹിഷാസുരവധത്തിന് ശേഷം സ്തുതിക്കുന്നു वाग्वि प्रहर्ष बुलगोद्ग मचारु देहा देवाये यातदमिदम जगदात्मा शक्तिया निशेष देव बेना शक्ति समोहमौर्या तामांबिका महिला देव महर्षि पूजां भक्त्यान दास माविदा धातु शुभानिसाना यस्या प्रभावमधुलं भगवानन्तो ब्रह्मा हरश्चन हि च सा चंडिका किल जगत परिपालनाया चाशुभ पयस्य मदिं करोदु या श्री स्वयं सुकृति नाम भवनेश्वर लक्ष्मी पापात्मनाम हृदयेषु बुद्धि श्रद्धा सदा कुलजन प्रभवस्य लज्जा तां त्वां न दास्म परिपालय देवी विश्वम् किं वर्णयाम तव रूपमचिन्त्यमेद् किं चादिवीर्यमसुरक्षय कारि भूरि किञ्चाहवेषु चरितानि तवादियानि सर्वेषु देव्यासुरदेवगणादिकेषु हेतुसमस्तजगतां त्रिगुणाभिदोषे न ज्ञायसे

तिं प्रयाति सकलेषु मखेषु देवी स्वाहा वै पितृगणस्य च तृप्तिहेदो उच्चार्यसे त्वमदये वने स्वथा च या मुक्तिहे दुरे विचिंद्या महा व्रतात्वं अभ्यास्यसे सुनियदे प्रियतत्व सारे मुक्षाप्ति पीर्मुनि पीरस्थ समस्त दोषेर् विद्यासिसा गीतरम्यपदपाठपदां च साम्ना देवी त्रयी भगवती भवभावनाय वार्ता च मेदासि देणीविदिदाखिल शास्त्रसारा दुर्गासि दुर्गभवसागर नौरसङ्गा श्रीकैढपारिहृदयैककृताधिवासा गौरी त्वमेव शशिमौली कृतप्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्रा िम्बानुकारि अत्यद्भुतं प्रहृदमाप्तरुषा तदा वक्त्रं विलोक्य सहसा महिषा सुरेणा दृष्ट्वा तु देवी कुपिदं भ्रुकुडीकरालम् उद्यच्च शाङ्कसदृशच्च वियन्न सद्या मोज महिषास्तदीव चित्रं कैर्जीव्य देहि कुपितादर्शनेन देवी प्रसीदपरमा भवति भवाय सद्यो विनाशयसि को भवति कुलानि विज्ञातमेदधुनैव यदस्तमेधादं बलं सुविपुलं महिषा ते सम्मदा जनपदेषु धनानि तेषां तेषां येषां सिनज सेददि धर्मावर्गा धन्यास्त एव निवृतात्मज भृत्यधारा येषां सदाभ्युदय भवति प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्माण्यत्यादृतं प्रतिदिनं सुहृदि करोति स्वर्गं प्रयाति च ततो भवति प्रसादात् लोकत्रयेऽपि फलदाननुदेवि तेना दुर्गेश मृदाहरसि बीति मशेष जंतो स्वस्ते स्मृधामदिमदि व शुभां ददासि दारिद्र्य दुख भय हारिणी कतु तो धन्या सर्वोपक कार्य करणाय सतारत्र चित्ता ृदैर्जगतु वैदि सुखं तते कुर्वन्तु नाम नरकाय चिराय पापं सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मध्वे दिनो न महितान् विनिहंसि देवि दृष्ट्वैव किं न भवति प्रकरोति तस्मा सर्वासुरानरिषु नीषूयन् हिणोषि शस्त्रम् लोकान् प्रयां दुरिभवो शस्त्रपोधार्भवति तेषु हि प्रभानिकर साध्वी गड्गाप्रभानिकरविस्फुरणे स्ततोऽग्रे शोलाग्रकान्तिनिवहेन दृशोऽ यन्नागदा विलयमंशुमधिन्दुगङ्गा योग्याननं तव विलोकयदां तदेतद् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तदेतद विचिन्त्यम् अतुल्यमन्ये वीर्यं च हन्द्रहृदेव पराक्रमाणां वैरिष्वपि प्रकटितैवदया त्वयेतम् केनोपमा भवतु ते पराक्रमस्य रूपं च शत्रुभयकार्यती हारि चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव वर देवि वरदे भुवनत्रयेपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रादं त्वया समरमूर्धनीतेऽभिहत्वा नीतादिवं रिपुगणाभयमप्यपास्ता मस्मादमुन्मदसुरारिभवं नमस्ते शूलेन पाहि नो देवि पाहि गड्केन चाम्बिके घण्ड्वास्वनेन न पाहि चाभ्यानिस्वनेन च चा। राज्यां रक्ष प्रतीज्यां च च चण्डिगे रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तदेश्वरे सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यन्तघोराणि नैरक्षास्मांस्तदाम्भुवम् गद्गशोलगदादीनि यानि शास्त्राणि ते विके करपल्लवसङ्गीनि तैरस्मान् यक्ष सर्वदा ऋषिरुवाचा एवं स्तुता सुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवे अर्चिता जगदां धात्री तदा गन्धानुलेबने भक्त्या समस्ते त्रिदशैर्दिव्यै धूपैः सुधोपिता प्रसाद सुमुखी समस्तान् प्रणदान् सुरा देवी वाचा व्रियतां त्रिदशा सर्वे यदस्मत्तोऽभिवाञ्छितम् देव ऊजु भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयं निहता शत्रुरस्माकं महिषासुरा यदि वा विवरो देयस्त्वयास्माकं महेश्वरी संस्मृता संस्मृता त्वं नो हिंसेधा परमापदा यश्च मर्त्यस्तवैरेपि स्वां तस्य वित्तर्ति विभवैर्धनधारादिसम्पदां हृदये स्म प्रसन्ना त्वं भवेदा सर्वधाम्बिके ऋषिरुवाच इति प्रसादित देवेर्जगतोऽर्थे तदात्मना दा तदेत्युक्त्वा भद्रकाले बभूवान्दर्हितान्न्र इत्येतत्कदिदं भोपा सम्भोधा सायधा पुरा। देवी देवशरीरेभ्यो जगत्त्रय हि दैषिणी पुनश्च गौरी देहात् सा समुद्बोधाय ता वदाय दुष्टदैत्याना तथा शुम्भनिशुम्भयो रक्षणाय च लोकानां देवानामुपकारिणि तच्छृन्नुमयाख्यातम् यदावत् कथयामि ते ह्रीं ॐ श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्युतुथ